हम सब पे दया करम कर जोड़ के फिर खड़ा है तेरे आगे सारा जमाना। हिम्मत जरा बढ़ाना है मिलके इसे हराना। हिम्मत जरा बढ़ाना है मिलके इसे हराना। हिम्मत जरा दिखाना है मिलके इसे हराना। हैदराबाद से आत्मनिर्भर हो रहे स्वस्थ भारत की पूरी कहानी मेरे साथ। विश्व की सबसे ऊंची प्रतिमा के पास से मैं पेश करूंगी देश के बढ़ते पर्यटन उद्योग की तस्वीर। देखिए हमारे साथ आजादी का अमृत महोत्सव, 75वां स्वतंत्रता दिवस 15 अगस्त दिन भर सिर्फ डीडी न्यूज पर। अज्ञानतिमिरव्रातच्छेदिनी मुषसम्पराम् देवीं स्वतन्त्रतां वन्दे चित्कलां पारमेश्वरीं। देशभक्तान् हि वन्देऽहं तान् बलीकृतजीवितान्। अशस्त्रा वा सशस्त्रा ये राष्ट्रदैवतवादिनः। शास्त्रेण सह शस्त्रशक्तिं देशभक्तिं च परिपालयितुं सदा सिद्धाः प्रियाः प्रेक्षकाः बन्धुत्वकीर्तेः दिव्यां भवितव्यतां भावयन्ति अहमस्मि एषा उपस्थिता सत्यप्रिया। स्वतन्त्रतायाः समानतायाः सत्यसम्पूरितस्थिरतायाः च सुभावः सर्वत्र सम्प्रसरेत् इति हृदि भावयन् नागरिकीं स्वतन्त्रतां सन्धारयन् अहमेष उपस्थितः नारायणदत्तः। दर्शकाः, स्वतन्त्रतायाः अनुपमवैभवे न कदा अपि वयं विस्मरेम हुतात्मनः सर्वान्। सत्यं सत्यप्रिये प्रिय प्रेक्षकाः, हुतात्मानः ते तु नम्याः ये आसन् भवन्ति च देशसेवैकव्रताः राष्ट्रसपर्या सिद्धाः। जाता न ये नियतकर्मफलानि भुक्त्वा काले विनाशमुदरं भरिणो व्रजन्ति। धन्यः स एव निजराष्ट्रसपर्ययायो विस्तारयन् भुवि यशो निधनं प्रयाति। अपने कर्मों के अनुसार नियत परिणाम पाते हुए केवल अपना पेट भरने वाले भी काल कवलित होते ही हैं, परंतु जो अपने देश धर्म पर मर मिटकर अपनी यशोगाथा इस धरा पर छोड़ जाता है, वस्तुतः वो ही धन्य है। They also die who work only for themselves, but those who die in the name of their country and duty are truly blessed. They leave behind a trail of glory. शोभनम्। नारायणदत्त ननु निजराष्ट्रसपर्या एव प्रापयति यशः पदवीं स्वतन्त्रराष्ट्रस्य वास्तविकीम् आशीराशिं च। निःसंशयम्। दर्शकाः, स्वं तन्त्रं तु भवति अभीष्टम् अस्माभिः वार्ता प्रसारणाय अपि। तद् यथा वार्तानां संकलनम्, अनुवादः, सम्पादनं, ततः चलच्चित्र संयोजनमपि वस्तुतः वार्तातन्त्ररूपम्। नूनम् तर्हि एतदेव पारम्परिकं स्वकीयं तन्त्रम् उपयुज्य उपस्थापयामः भवत्समक्षम् एताः प्रवाहि वार्ताः।
स्वतन्त्रतायाः 75 वर्षपरे क्रमे देशः स्वाधीनतायाः अमृतमहोत्सवम् आचरन् अस्ति। एतस्मिन् अवसरे ग्रामे नगरे समस्त राष्ट्रे एव विभिन्नाः कार्यक्रमाः आयोजिताः सन्ति। स्वतन्त्रतायाः अमृतमहोत्सवः इति एवं नाम्ना सशस्त्रबलानि रक्षामन्त्रालयस्य च विभिन्नानि सङ्घटनानि सम्पूर्णे देशे भारतस्य स्वतन्त्रतायाः 75तमं वार्षिकोत्सवम् आलक्ष्य विभिन्नान् कार्यक्रमान् कुर्वन्ति। रक्षामन्त्री राजनाथसिंहः एतेषां कार्यक्रमाणाम् औपचारिकं शुभारम्भं कृतवान्। देशे सर्वत्र फिट इंडिया फ्रीडम रन 2.0 इति एतस्य अभियान विशेषस्य शुभारम्भः जातः। केन्द्रीय खेलमन्त्री अनुराग सिंहः दिल्ल्याम् एतस्य आरम्भं कृतवान्। सः देशवासिनः फिटनेस की डोज आधा घंटा रोज इति मन्त्रम् अनुसर्तुम् आहूतवान्। एतद् एव आधृत्य देशे प्रत्येकस्थाने जनाः उत्साहपूर्वकं धावन कार्यक्रमे सहभागितां कृतवन्तः। कोरोना विरुद्धे युद्धे सहायतायाः द्वितीये चरणे केन्द्रेण राज्येभ्यः प्रायः 14,000,800 कोटि रूप्यकाणां प्रथमांश राशिः दत्तः। कोरोनायाः नासिकापरस्य सूच्यौषधस्य द्वितीय तृतीय चरणाभ्याम् अनुमतिः। भारत बायोटेक समवायेन नासिकाद्वारा औषधिप्रयोगः विकसितः अस्ति। अफगानिस्ताने स्थितिः इतः अपि चिन्त्या। तालिबानेन देशस्य अनेकेषु स्थानेषु अधिकारः कृतः। देशस्य प्रमुखप्रान्तः कान्धारः अपि अधुना तालिबानस्य अधीनः जातः। नागरिकान् सुरक्षितरूपेण ततः बहिः आनेतुं संयुक्तराज्य अमेरिका, ग्रेट ब्रिटेन च सैनिकान् प्रेषयिष्यति। संयुक्तराष्ट्रियेण अभिकरणेन प्रतिवेशि देशेभ्यः शरणार्थिनां कृते सीमाः न पिधातुं परामर्शः दत्तः अस्ति। टोक्यो ओलिम्पिक इति क्रीडा महाकुंभे भारतीयं ध्वजम् उत्तोल्य देशं प्रत्यागतानां क्रीडकानां भव्यं स्वागतं जातम्। प्रियेषु क्रीडकेषु लोकाः पुष्पवर्षां कृतवन्तः। भारत शासनम् अपि सर्वेषां पदकविजेतॄणां सम्माननं कृतवत्। सप्रवाहं प्रस्तुताः प्रवाहि वार्ताः। दर्शकाः, वयमपि स्वतन्त्रतायाः प्रवाहं गत 75 वर्षेभ्यः निरन्तरम् अनुभवामः। इमामेव निरन्तरतां चिरन्तन पदवीं प्रापयितुं गतवर्षतः एव उद्यतः अस्मदीयः प्रधानमन्त्री अमृतं महोत्सवं परिपालयितुं प्रतिभारतीयं प्रार्थितवान्। तामेव अमृतत्व प्रापिकां प्रार्थनां स्वातन्त्र्य वैभवेन सह प्रतिफलितां पश्यामः एतत् प्रतिवेदन प्रस्तुतिद्वारा। समग्रं भारतम् एतस्मिन् क्रमे स्वतन्त्रतायाः 75तमं गौरवपूर्णं वार्षिकोत्सवम् आचरति। 200 वर्षाणि यावत् जातः स्वतन्त्रतायाः संग्रामः अथ च असंख्यानां भारतवासिनां बलिदानम् एतयोः फलस्वरूपेण प्राप्तायाः स्वतन्त्रतायाः 75 वर्षक्रमे देशे सर्वत्र उत्साहः अस्ति। साथियों, जब हम गुलामी के उस दौर की कल्पना करते हैं जहां करोड़ों करोड़ लोगों ने सदियों तक आजादी की एक सुबह का इंतजार किया, तब ये एहसास और बढ़ता है कि आजादी के 75 साल का अवसर कितना ऐतिहासिक है, कितना गौरवशाली है। इस पर्व में शाश्वत भारत की परंपरा भी है, स्वाधीनता संग्राम की परछाई भी है और आजाद भारत के गौरवान्वित करने वाली प्रगति भी है। एतस्मिन् महोत्सवे देशे अनेके कार्यक्रमाः आयोजिताः भवन्ति। अत्र हि जनगण मन इति राष्ट्रगान प्रस्तुतेः बृहद् अभियानं चलति। एतस्य अन्तर्गतम् आग्रहः अस्ति यत् देशवासिनः राष्ट्रगानस्य प्रस्तुतिं कुर्वन्तः स्वनिर्मितं चलच्चित्रं www.rashtragan.in इत्यत्र वेबफलके उपस्थापयेयुः। एतेन सह एव देशे स्वच्छतायाः अभियानमपि चलति। तत्र एव आभारतं फिट इंडिया फ्रीडम रन 2.0 इति एतस्य अपि शुभारम्भः जातः।
अमृत महोत्सवस्य श्रृंखलायां सशस्त्रबलानि रक्षामन्त्रालयस्य च विभिन्नानि संघटनानि अपि देशे अनेकान् कार्यक्रमान् आयोजयन्ति। रजतौसिप विहितं गवीश द्विवेद्यनुदितं नारायणदत्त स्वरांकितं च वार्तावली वृत्तं डीडी न्यूज़। प्रियाः प्रेक्षकाः, शस्त्रशक्ति संरक्षिता स्वतंत्रता यदि शास्त्रशक्त्या अपि संवर्धिता भवेत् तदा एव स्वातन्त्र्यं प्रतिनागरिकं स्यात् तत्त्वतः संवलितम्। शास्त्रं तु भवति बहुधा लोकोपकारकम् एव। स्वतन्त्रता विषयम् एव समीक्षामहे चेत् तदा शास्त्रपरं संस्कृत साहित्यं तदीय योगदानं च न अस्ति कथमपि न्यूनम्। न न्यूनम् इति तु नूनम्। अतएव दर्शकाः संस्कृतेन सह स्वतन्त्रतया सह संस्कृतस्य च महनीयं सम्बन्धम् अद्य सारतः अध्यन्तर्जालं समीक्षितुमस्ति उपस्थितः जयपुरस्थः शास्त्रसिद्धान्तनिपुणः साहित्यशास्त्रधुरीणः आचार्यः रमाकान्तपाण्डेयवर्यः। आचार्याः वार्तावली कार्यक्रमस्य 300तमे विशिष्टे संस्करणे स्वतन्त्रतायाः 75 वर्षपूर्तिम् उपलक्ष्य अहं वाक्पुष्पैः भवतां हार्दिकं स्वागतं करोमि। नमस्काराः। नमस्काराः जोशी महोदयाः, धन्यवादाः। वस्तुतः स्वतन्त्रता संग्रामस्य अस्मिन् अमृत महोत्सव कार्यक्रमे समागत्य अहमपि हर्षप्रकर्षम् अनुभवामि। आचार्याः, अद्य सम्पूर्णम् अपि राष्ट्रं स्वतन्त्रतायाः अमृत महोत्सवे निमग्नम् अस्ति। अतः अहं सर्वप्रथमं ज्ञातुम् इच्छामि यत् विपुले संस्कृत वाङ्मये कीदृशी राष्ट्रिया भावना विलसति। भवन्तः जानन्ति यत् अस्माकं या परंपरा वर्तते वैदिक साहित्यात् आरभ्य अद्यावधि या प्रसृता अस्ति तत्र अस्माकं राष्ट्रं देवता रूपेण प्रतिष्ठापितं वर्तते। इयं पृथ्वी च मातृरूपेण स्थापिता वर्तते। माता भूमिः पुत्रोऽहं पृथिव्याः इति यत् अथर्ववैदिकं वाक्यं वर्तते तत् विश्वस्मिन्नपि विश्वे विस्तृतम् अस्ति। एवमेव पुराण साहित्ये यदा वयं पश्यामः तदा उत्तरं यत् समुद्रस्य हिमाद्रेश्चैव दक्षिणं वर्षं तद् भारतं नाम भारती यत्र संततिः इति रूपेण अस्य भारतवर्षस्य महिमा वर्णितः वर्तते। अस्माकं समग्रस्य राष्ट्रस्य एका संकल्पना तत्र वर्णिता अस्ति। वस्तुतः न केवलं वैदिक साहित्ये पौराणिक साहित्ये अपितु कालिदासादीनामपि महाकाव्येषु भवति प्रभृति महाकवीनामपि साहित्ये राष्ट्रस्य महत्त्वं वर्णितं वर्तते। आचार्याः, भवद्भिः संस्कृत वाङ्मयतः राष्ट्रैक्यस्य अखण्ड ज्योतिः निदर्शितं। परं पुनरपि प्रष्टुम् इच्छामि यत् स्वातन्त्र्य संग्रामे संस्कृत विदुषाम् अस्ति कीदृशम् अवदानम्। बहु सम्यक् अयं प्रश्नः वर्तते। सुनील महोदय, वस्तुतः यदा आंग्ल शासकानाम् अत्याचाराः क्रौर्यम् अस्मिन् राष्ट्रे समभवत् तदा ते अतीव क्षुब्धाः जाताः। भवन्तः श्रुतवन्तः स्युः एकः मैकाले नामकः कश्चन आंग्लः अत्र आगतः आसीत्। तेन संस्कृत भाषायाः महती क्षतिः कृता। तदानीं तस्य आगमनात् पूर्वम् अस्माकं राष्ट्रे संस्कृतम् एव माध्यम भाषा आसीत्। राजकार्यस्य भाषा अपि संस्कृतम् आसीत्। किन्तु अयं मैकाले जानाति स्म यत् यावत् संस्कृतस्य क्षतिः न क्रियते, यावत् अस्माकं गुरुकुलानि न विनश्यन्ति, तावत् सांस्कृतिक साम्राज्यं भारते तेषां न भवितुमर्हति। अतः ते किं कृतवन्तः, आदौ संस्कृतस्य विच्छेदं कृतवन्तः, संस्कृतं मुख्यधारातः दूरीकृतवन्तः। अनन्तरं ते अस्माकं संस्कृतौ
अस्माकं साम्राज्ये अधिकारं कर्तुं प्रयतितवन्तः। तो एवं अस्माकं ये संस्कृत विद्वांसः आसन् ते अतीव क्षुब्धाः जाताः तद्दृष्ट्वा। अतः ते किं कृतवन्तः, स्वातंत्र्य संग्रामस्य आंदोलने ते अहमिकया भागं गृहीतवन्तः। अस्माकं चंद्रशेखर आजादः सः तदानीं 15 वर्षदेशीयः आसीत्। सः मध्यमा कक्षायां काशिक राजकीय संस्कृत महाविद्यालये पठन् आसीत्। यदा महात्मा गान्धिनाम् असहयोग आंदोलनस्य भूमिकां सः कृतवान्, तदा असहयोगी छात्र समितिः इति एकां संस्थां निर्माय सः तन्माध्यमेन आङ्ग्लानां विरोधं कृतवान्, अथ च आत्मानम् आजाद इति घोषितवान्। तत्र अहं वदामि, आजाद शब्दस्य अर्थं स्वतन्त्रः इति जनाः स्वीकुर्वन्ति, किन्तु तत्र अस्माकं विद्वांसः स्वीकुर्वन्ति यत् आङ्ग्लाः अजाः सन्ति। अजाः माने छाग्याः, और ताः अजाः अति खादति इति आजादः। तो यह आङ्ग्ल शासकान् अजारूपान् खादति अर्थात तेषां नाशं करोति, सः आजादः। तो चंद्रशेखर आजादः तत्र आसीत्। अन्ये शिवकुमार शास्त्री सदृशाः, अप्पा शास्त्री राशिवडेकर सदृशाः, अस्माकं हरिदत्त पालीवाल निर्भय सदृशाः अनेके संस्कृत विद्वांसः तदानीम् अहमिकया भागं गृहीतवन्तः। आचार्याः मन्यते यत् स्वातंत्र्य संग्रामस्य दिनेषु विविध पत्र पत्रिकाणाम् आसीत् महती भूमिका। विशेषतः संस्कृत पत्रकारिता माध्यमेन स्वातंत्र्य प्राप्तेः महनीये उत्सवे कथं राष्ट्रवासिनः जागरिताः प्रचोदिताश्च। बहु सम्यक् भवद्भिः उक्तं यत् संस्कृत पत्रकारिता माध्यमेन अस्माकं ये संपादकाः आसन् पत्रिकाणां, ते जनजागरणं कृतवन्तः। तेषु यद्यपि शताधिकाः पत्रिकाः तस्मिन् काले आसन्, किन्तु तेषु अप्पा शास्त्री राशिवडेकर महोदयानां या संस्कृत चंद्रिका आसीत्, अथ च एका अपरा पत्रिका आसीत् सुनृतवादिनी। अन्या ऋषिकेश भट्टाचार्याणां पत्रिका लाहौरतः निस्सरति स्म। एवं बहवः पत्रिकाः आसन्। तेषु अप्पा शास्त्री राशिवडेकर महोदयः अतीव निर्भीकः आंग्ल शासकानां विरुद्धम् अग्निवृष्टिं करोति स्म। तस्य संपादकीयानि यानि आसन्, अथ च तस्य यानि काव्यानि आसन्, तत् पठित्वा श्रुत्वा च अस्माकं विदुषां हृदये अथ च यूनां हृदये राष्ट्रभक्तिः जागर्ति स्म। यदा लोकमान्य बाल गंगाधर तिलकः कारागारे पिहितः आंग्ल शासकैः, तदा अप्पा शास्त्री राशिवडेकर महोदयः अतीव प्राबल्येन तेषां आंग्ल शासकानां विरोधं कृतवान्। अथ च यः निगडः भवति, हथकड़ी यदुच्यते, हथकड़ी यः निगडः तिलक महोदयानां हस्ते बद्धः आसीत्, तस्य अपि धन्यतां सः कीर्तितवान् यद् अद्य निगडः वस्तुतः भूषणं जातः, अद्यावधि तु तद् दूषणम् आसीत्। एवमेव रामनाथ प्रणयी प्रभृतयः ये गीतकाराः आसन्, ए हिरणं नो मरणं चिन्तय इत्यादि रूपेण ते गीतानि लिखित्वा, अथ च हरिदत्त पालीवाल निर्भय प्रभृतयः ये संस्कृत कवयः आसन्, अथ च सुभाष चंद्र बोसस्य दले ते आसन्, तेपि सम्यक्तया गीतानि लिखित्वा अस्माकं ये जनसामान्याः ये आसन् तेषां कृते ते प्रेषितवन्तः। लोके तेषां गानं भवति स्म। एवं अस्माकं संस्कृत विदुषां, संस्कृत छात्राणां महती भूमिका संस्कृत पत्रकारिता माध्यमेन स्वातंत्र्य संग्रामे अभवत्। आचार्याः, जानीमः वयं प्रसिद्धानां वीर सावरकर वर्याणां राष्ट्रप्रेम भावनां, तैः विरचितस्य तेषु आधृतस्य च संस्कृत साहित्यस्य विषये अपि अत्र उद्घाटनं कुर्वन्तु कृपया। वीर सावरकर महोदयानां संस्कृत साहित्येपि अतीव सम्मानः वर्तते। अस्माकं ये श्रीधर भास्कर वर्णेकर महोदयाः महान्तः सुख्याताः कवयः आसन्, तैः विनायक वैजयन्ती इत्याख्यम् एकं खण्डकाव्यं
प्रणीतम अभवत् नैकानि नाटकानि तेषां जीवनम् उपजीव्य लिखितानि वर्तन्ते नाटकानि प्रणीतानि अस्ति एवं च ये अस्माकं पलसुले महोदयः ये पूना विश्वविद्यालयस्य संस्कृत प्रगताध्ययन केन्द्रे प्राध्यापकाः आसन् महान्तः वैयाकरणाः आसन् तैः वैनायिकम् इति 25 सर्गात्मकं महाकाव्यं प्रणीतं ते एवं प्रतिपादितवन्तः सन्ति यत् सावरकर महोदयाः महासत्त्वाः आसन् ते महानायकाः आसन् आचार्याः भवद्भिः संस्कृत साहित्ये समुपबृंहितायाः राष्ट्रीय चेतनायाः राष्ट्रैक्य भावनायाश्च निदर्शनम् अस्माकं दर्शकानां कृते कृतम् अतः भवद्भ्यः हार्दान् धन्यवादान् वितनोमि पौनः पुण्येन नमस्काराः धन्यवादः भवतां कृतेपि दूरदर्शन कृतेपि च अथ च भवतां सर्वेषां कृते अमृत महोत्सवस्य वर्धापनम् शोभनः संस्कृत स्वातन्त्र्य सम्पूरितः संवादः अयम् अस्मदीयाः प्रेक्षकाः तु बहुस्नेहभावं भजन्ते गीतानुवादस्पर्धायाम् अपि यत्र साम्प्रतिकं गीतमस्ति छात्राणां शिक्षकस्य च पारस्परिकसंवादेन सह राष्ट्रस्वरूपोद्घोषकम् एतत्। हमने सुना था एक है भारत सब मुल्कों से नेक है भारत लेकिन जब नजदीक से देखा सोच समझ कर ठीक से देखा हमने नक्शे और ही पाए बदले हुए सब थोड़े ही पाए एक से एक की बात जुदा है धर्म जुदा है जात जुदा है आपने जो कुछ हमको पढ़ाया वो तो कहीं भी नजर न आया। दर्शकाः संवादमयम् एतद् राष्ट्रस्वरूपोद्घोषकं हिंदी गीतं संस्कृते अनूद्य दिनद्वयाभ्यन्तरे प्रेषणीयम्। अथ जानन्ति एव भवन्तः यद् यथाक्रमम् अग्रिमे अंके स्पर्धा विजेतुः घोषणा करिष्यते इति। प्रिय प्रेक्षकाः स्वतन्त्राः सन्तः अपि वयं कालिके पारतन्त्र्ये तु बद्धाः एव। परम् एतां परतन्त्रतां पृष्ठीकृत्य स्वतन्त्रतानन्दसागरे निमग्नाः भवेम वयम्। स्वातन्त्र्याय नमस्तस्मै यस्यानुप्रतियोगिनौ शिवो मृणालसूत्रस्य यथा चक्रावदम्पति। प्रियस्त्रिवर्णो विजयी विश्वे भूयादुचे ध्वजोऽस्मदीयः प्रियस्त्रिवर्णो विजयी विश्वे भूयादुचे ध्वजोऽस्मदीयः प्रियस्त्रिवर्णो विजयी विश्वे भूयादुचे ध्वजोऽस्मदीयः शक्ति सततम वर्षन दाता प्रेम सुधा सरितो वय सरता वीरा नाम हर्ष प्रविधान मातृभुवस्तन मनोनिधान प्रियस्त्रिवर्णो विजयी विश्वे भूयादुच्चै ध्वजोऽस्मदीयः प्रियस्त्रिवर्णो विजयी विश्वे भूयादुच्चै ध्वजोऽस्मदीयः। देहि स्नेहिन् वीरदलत्वं देशिक धर्मे याहि उचितम् देहि स्नेहिन् वीरदलत्वं देशिक धर्मे याहि उचितम् देहि स्नेहिन् वीरदलत्वं देशिक धर्मे याहि उचितम् सम्मिलित्वा सर्वैर्गेयम् स्नितो भारतदेशोऽस्माकम् प्रियस्त्रिवर्णो विजयी विश्वे भूयादुच्चै ध्वजोऽस्मदीयः प्रियस्त्रिवर्णो विजयी विश्वे भूयादुच्चै ध्वजोऽस्मदीयः प्रियस्त्रिवर्णो विजयी विश्वे भूयादुच्चै ध्वजोऽस्मदीयः।
सर्वः प्राणो यायात् तस्य गौरवं नैव तु गीयात् कामं सर्वः प्राणो यायात् अस्य गौरवं नैव तु गीयात् कामं सर्वः प्राणो यायात् विजित्य दर्शं सत्येनैव पूर्णः प्रणस्तदेव प्रियस्त्रिवर्णो विजयी विश्वे भूयादुच्चैर्ध्वजोऽस्मदीयः प्रियस्त्रिवर्णो विजयी विश्वे भूयादुच्चैर्ध्वजोऽस्मदीयः प्रियस्त्रिवर्णो विजयी विश्वे भूयादुच्चैर्ध्वजोऽस्मदीयः प्रियस्त्रिवर्णो विजयी विश्वे भूयादुच्चैर्ध्वजोऽस्मदीयः